सर्वस्मै नमः ओं सर्वोपास्याय नमः सर्वकर्त्रे नमः सर्वनेत्रे नमः सर्वसिद्धिप्रदाय नमः सर्वसिद्धाय नमः सर्ववन्द्याय नमः महाकालाय नमः महाबलाय नमः हेरम्बाय नमः लम्बजठराय नमः ओं ह्रस्वग्रीवाय नमः मदोत्कटाय नमः महावीराय नमः मन्त्रिणे नमः मङ्गलदायिने नमः प्रथमाचार्याय नमः ब्राह्मणाय नमः प्रमोदाय नमः मोदकप्रियाय नमः धृतिमते नमः कामिने नमः कवित्तपरसप्रियाय नमः ओं ब्रह्मचारिणे नमः ओं ब्रह्मरूपिणे नमः ओं ब्रह्मविदे नमः ओं ब्रह्मवन्दिताय नमः ओं जिष्णवे नमः ओं विष्णुप्रियाय नमः ओं भक्तजीविताय नमः जितमन्मदाय नमः ऐश्वर्यदाय नमः ओं गुहजायसे नमः ओं सिद्धसेविताय नमः विघ्नहर्ते नमः विश्वनेत्रे नमः स्वरविराजे नमः स्वराजे नमः ओं रेपदे नमः वाक्पदे नमः ओं श्रीमते नमः शृङ्गारणे नमः तत्वत्सलाय नमः शिवप्रिया नमः शीघ्रकारणे नमः शाश्वताय नमः शिवनन्दना नमः बलोदता नमः भागम्या नमः भवात्मया नमः महादेव मङ्गलदायिनी नमः महेशाय नमः सत्यधर्मिणे नमः सदाधाराय नमः शुभाङ्गाय नमः शुभ्रदन्ताय नमः ओं शुभदाय नमः शुभविग्रहाय नमः पञ्चपातकनाशिनी नमः ओं पार्वती प्रियनन्दनाय नमः ओं विश्वेशाय नमः विदाराध्यपदाय नमः वीरवराग्रगाय नमः कुमारगुरुवन्द्याय नमः कुञ्जरासुरभञ्जनाय नमः वल्लभावल्लभाय नमः वरवयागराम्बुजाय नमः सदागरहस्ताय नमः सदागरगणाधराय नमः पञ्चहस्ताय प्रधानेशाय नमः पुराधराय नमः वरसिद्धि विनायक स्वामिने नमः नानाविध परिमलपत्रपुष्पाञ्जलिं समर्पयामि खण्डध्वजनारिकेल बीजापुरवरणनिवेदनं समर्पयामि मध्ये मध्ये पुराणं समर्पयामि मध्ये मध्ये पानीयं समर्पयामि ऋतोभिधानं सत्त्वं प्रक्षालयामि पादां प्रक्षालयामि ताम्बूलं समर्पयामि आचमनीयं समर्पयामि नीराजनं सन्दर्शयामि श्रीवरसिद्धिविनायक स्वामी देवताभ्यो नमः हिरण्यपात्रं मधोः पूर्णं ददाति मदव्योधानेरेकदा ब्रह्मणोपहरति एकदैव जमानायुस्तेजो ददाति तत्पुरुषाय विद्महे महादेवाय तन्नो रुद्रः प्रचोदयात् पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो रुद्रः प्रचोदयात् विघ्नेश्वराय नमः नीराजनं सन्दर्शयामि विघ्नेश्वर वरद गोविन्द गोविन्द ओं गं गणपतये नमः मन्त्रपुष्पं समर्पयामि प्रदक्षिणचेण्डी यानि कानि च पापानि जन्मान्तरकृतानि जातानि तानि वृणसन्ति प्रदक्षिणं पदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवात्रा मां कृपया देव शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक यथाशक्ति प्रदक्षिणनमस्कारं समर्पयामि छत्रमाच्छादयां चामराभ्यां जनक्षान्दर्शामि तां श्रावयां वाजहन्वशस्कारारहयां गजानारहयां मूषिकानारहयामि आन्धोलिकानारहयां समस्तदेवोपचार राजोपचार शिक्षोपचार भक्त्योपचार पूजां समर्पयामि अनया ध्यानावाहनादि षोडशोपचारपूजया सुप्रीतापकर्णावरदाभवन्तु विनायकप्रसादसिद्धिरस्तु అన్ని భాగాలు నాకే టోల్ గేట్ దాటిపోతేనే గోయిందా గోయిందా అని అడుగుతుండే. అవునా అవుతే ఎప్పుడు పోయినావు కదమ్మా? అగ్రభాగం ఏదో కార్లో పోతుంటాం కదా. అగ్రభాగం నేనేం తీసుకున్నాను అసలు? ఓం గణాధ్యక్షాయ నమః ఓం విఘ్నరాజాయ నమః ఓం వినాయకాయ నమః ఓం ద్వైమాతురాయ నమః ఓం సుముఖాయ నమః ఓం ప్రముఖాయ నమః ఓం సన్ముఖాయ నమః కృతినే నమః ఓం జ్ఞానదీపాయ నమః ఓం సుఖానిదయే నమః సురాధ్యక్షాయ